सत्सङ्गेऽपि कुसङ्गो योऽज्ञेयः सोऽपि मुमुक्षुभिः। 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 तत्सङ्गश्च न कर्तव्यो हरिभक्तेः कदाचन। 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 सत्सङ्गेऽपि कुसङ्गो योऽज्ञेयः सोऽपि मुमुक्षुभिः।
तत्सङ्गश्च न कर्तव्यो हरिभक्तेः कदाचन सत्सङ्गेऽपि कुसङ्गो यो ज्ञेयः सोऽपि मुमुक्षुभिः तत्सङ्गश्च न कर्तव्यो हरिभक्तेः कदाचन सत्सङ्गेऽपि कुसङ्गो यो ज्ञेयः सोऽपि मुमुक्षुभिः तत्सङ्गश्च न कर्तव्यो हरिभक्तेः कदाचन सत्सङ्गेऽपि कुसङ्गो यो ज्ञेयः सोऽपि मुमुक्षुभिः तत्सङ्गश्च न कर्तव्यो हरिभक्तेः कदाचन सत्सङ्गेऽपि कुसङ्गो यो ज्ञेयः सोऽपि मुमुक्षुभिः तत्सङ्गश्च न कर्तव्यो हरिभक्तेः कदाचन सत्सङ्गेऽपि कुसङ्गो यो ज्ञेयः सोऽपि मुमुक्षुभिः तत्सङ्गश्च न कर्तव्यो हरिभक्तेः कदाचन सत्सङ्गेऽपि कुसङ्गो यो ज्ञेयः सोऽपि मुमुक्षुभिः तत्सङ्गश्च न कर्तव्यो हरिभक्तेः कदाचन सत्सङ्गेऽपि कुसङ्गो यो ज्ञेयः सोऽपि मुमुक्षुभिः तत्सङ्गश्च न कर्तव्यो हरिभक्तेः कदाचन सत्सङ्गेऽपि कुसङ्गो यो ज्ञेयः सोऽपि मुमुक्षुभिः तत्सङ्गश्च न कर्तव्यो हरिभक्तेः कदाचन सत्सङ्गेऽपि कुसङ्गो यो ज्ञेयः सोऽपि मुमुक्षुभिः तत्सङ्गश्च न कर्तव्यो हरिभक्तेः कदाचन सत्सङ्गेऽपि कुसङ्गो यो ज्ञेयः सोऽपि मुमुक्षुभिः तत्सङ्गश्च न कर्तव्यो हरिभक्तेः कदाचन सत्सङ्गेऽपि कुसङ्गो यो ज्ञेयः सोऽपि मुमुक्षुभिः तत्सङ्गश्च न कर्तव्यो हरिभक्तेः कदाचन सत्सङ्गेऽपि कुसङ्गो यो ज्ञेयः सोऽपि मुमुक्षुभिः तत्सङ्गश्च न कर्तव्यो हरिभक्तेः कदाचन सत्सङ्गेऽपि कुसङ्गो यो ज्ञेयः सोऽपि मुमुक्षुभिः तत्सङ्गश्च न कर्तव्यो हरिभक्तेः कदाचन सत्सङ्गेऽपि कुसङ्गो यो ज्ञेयः सोऽपि मुमुक्षुभिः तत्सङ्गश्च न कर्तव्यो हरिभक्तेः कदाचन